ॐ श्रीचैतन्यकानिफनाथाय नमः ॐ प्रबुद्धनारायणाय नमः ॐ ब्रह्मवीर्याकिताय नमः ॐ गजकर्णाय नमः ॐ जालन्धरपरमशिष्याय नमः ॐ कृपा प्रसादाय नमः ॐ गुरुभक्ताय नमः ॐ गुरुभीमाय नमः ॐ जालन्धरप्रियाय जा नमः ॐ गुरुचरणप्रियाय नमः ॐ गुरुभावप्रियाय नमः ॐ गुरुपासकाय नमः ॐ गुरुवाज्ञाधारकाय नमः ॐ गुरुभक्तिप्रियाय नमः ॐ अभिनन्दस्य प्राणप्रियाय नमः ॐ अखण्डबालब्रह्मचर्याय नमः ॐ योगेश्वराय नमः ॐ राजयोगाय नमः ॐ नाथसम्प्रदाय वृद्धिकरताय नमः ॐ शाबरी विद्या कर्ताय नमः ॐ प्रवीणाय नमः ॐ युद्धकर्मप्रवीणाय नमः ॐ अस्मयुद्धनिरुपाय नमः ॐ श्रीराज्यप्रवेशाकर्ताय नमः ॐ वायुनन्दनप्रियाय नमः ॐ सकलदेववस्त्रपरिधानकर्ताय नमः ॐ शिष्यरक्षकाय नमः ॐ ॐकारय नमः ॐ गोपीचन्दराजारक्षकाय नमः ॐ लोकपालकनाथाय नमः ॐ मैनाकिनी मैनाकिनीमचिन्द्रदर्शनकर्ताय नमः ॐ कानिफाय नमः ॐ कमण्डलोधारकाय नमः ॐ सन्न्यासधर्मपालकाय नमः ॐ त्रिकालज्ञानिने नमः ॐ त्रिशूलधारकाय नमः ॐ वैदिकधर्मपालकाय नमः ॐ वैष्णवपन्थपालकाय नमः ॐ हिन्दुधर्मरक्षकाय नमः ॐ भक्तरक्षकाय नमः ॐ सत्यप्रजाय नमः ॐ दुःखहरताय नमः ओं भक्ेशताय नम ओं भूतप्रेत पिशाचादंडकाय नम ओम नम ओं पावनकताय नम ओं शुभकताय नम ओं शिष्यवृंदिवृद्धिताय नम ओं शिवपूजकाय नम ओं दत्तात्रत्रत्रत्रत्रत्रत्रत्रत्रत्र पूजकाय नम ॐ भगवे वस्त्रपरिधानकर्ताय नमः ॐ ब्रह्मस्वरूपाय नमः ॐ गोरक्षकाय नमः ॐ गोरक्ष गुरुदर्शकर्ताय नमः ॐ शिवप्रियाय नमः ॐ दत्तात्रयप्रियाय नमः ॐ गुरुनिष्ठाप्रवर्तकाय नमः ॐ गुरु, गुरु उपदेशकर्ताय नमः ॐ तपोधनाप्रियाय नमः ॐ सुवर्णमुद्राकर्णधारकाय नमः ॐ रुद्राक्षधारकाय नमः ॐ सुवर्णपादुकधारकाय नमः ॐ सुवर्णानुष्ठानदण्डधरकाय नमः ॐ केसरीगन्धप्रियाय नमः ॐ सुगन्धिगन्धप्रियाय नमः ॐ विनम्रभावप्रजाय नमः ॐ प्रियाय नमः ॐ श्रीदिनानाथाय नमः ॐ दयासागराय नमः ॐ अवधूतचिन्तनप्रियाय नमः ॐ शिवशक्तिसम्पन्नाय नमः ॐ समाधियोगप्रियाय नमः ॐ अलक्षरवदनाय नमः ॐ सुगन्धि अत्तरप्रियाय नमः ॐ सुगन्धि नमः ॐ श्री दुष्टशिक्षकाय नमः ॐ वैष्णवाय नमः ॐ गुरुं गुरुब्राह्मैरक्षिकाय नमः ॐ योगिपुरुषस्य हितरक्षकाय नमः ॐ सकलरोगनिवारणकर्ताय नमः ॐ असाध्यकार्यसाधकाय नमः ॐ सर्वसौभाग्यदायकाय नमः ॐ त्रैलोक्यज्ञानदर्शकाय नमः ॐ सर्वदुःखविनाशकाय नमः ॐ सर्वरोगपिशाच्चबाधानिवारणाय नमः ॐ सकलदुष्टदोषनिवारणाय नमः ॐ श्रीसकलवृद्धिकराय नमः ॐ दृष्टग्रहनिवारणकर्ताय नमः ॐ पुत्रपौत्रादिवृद्धिकराय नमः ॐ प्रसन्नवदनाय नमः ॐ जगश्चिन्तकाय नमः ॐ राजयोगाय नमः ॐ महाबलाय नमः ॐ वैराग्यप्रियाय नमः ॐ सर्वशोकविनाशकाय नमः ॐ सर्वयन्त्रपरतन्त्रपरविद्याप्राकट्टयनाशाय करताय नमः ॐ ज्ञानपूर्तये नमः ॐ समाधिरूपिणे नमः ॐ समाधि अगरताय नमः ॐ सर्वसज्जनवन्दिताय नमः ओम अयराग्यनिधनाय नमः ओम कापालिकज्ञानीने नमः ओम कापलीकाचार्यय नमः ओम कापालिकराज नमः ओम कापलीका सुपन्थे नमः ओम कानहू पादगीत कर्ताय नमः ओम ब्रह्मचर्यांकिताय श्री संजवनी समाधि प्राप्तये नमः ॐ सिद्धचैतन्य कानिफनाथाय नमः निरंजन निरञ्जनादेश